श्री पुण्डरीकाक्ष स्तोत्रम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरं। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरं। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरं। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं। नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनम्। नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनम्। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनम्। भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिम्। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत। त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन। नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं। नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगम्। गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणम्। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं। जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनम्। नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनम्। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनम्। भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिम्। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत। त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन। नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं। नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगम्। गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणम्। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं। जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनम्। नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनम्। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनम्। भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिम्। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत। त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन। नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं। नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगम्। गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणम्। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं। जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनम्। नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनम्। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनम्। भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिम्। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत। त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच। नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन। नमस्ते सर्वलोकेश। नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। वराह उवाच नमस्ते पुण्डरीकाक्ष नमस्ते मधुसूदन नमस्ते सर्वलोकेश नमस्ते तिग्मचक्रिणे। विश्वमूर्तिं महाबाहुं वरदं सर्वतेजसं नमामि पुण्डरीकाक्षं विद्याविद्यात्मकं विभुम्। आदिदेवं महादेवं वेदवेदाङ्गपारगं गम्भीरं सर्वदेवानां नमस्ये वारिजेक्षणं। सहस्रशीर्षणं देवं सहस्राक्षं महाभुजं जगत्संव्याप्य तिष्ठन्तं नमस्ये परमेश्वरम्। शरण्यं शरणं देवं विष्णुं जिष्णुं सनातनं नीलमेघप्रतीकाशं नमस्ये चक्रपाणिनं। शुद्धं सर्वगतं नित्यं व्योमरूपं सनातनं भावाभावविनिर्मुक्तं नमस्ये सर्वगं हरिं। नान्यत् किञ्चित् प्रपश्यामि व्यतिरिक्तं त्वयाच्युत त्वन्मयं च प्रपश्यामि सर्वमेतच्चराचरम्। इति श्री पुण्डरीकाक्षस्तोत्रं। श्री पुण्डरीकाक्षार्पणमस्तु। ॐ श्री पुण्डरीकाक्षाय नमः।